आप सबकी प्रतीक्षा नैयर की तरफ से जय गणेश। कहीं करी रही आओ। वाह भाई, आज तो यहाँ मैं सोलंकी परिवार में आई हूँ। यहाँ पे देखो अपना आंकड़ा का गणेश जी विराजमान है। वो भाई इतना सुंदर गणेश जी है ये ना, अपने गणेश चतुर्थी का टाइम पे ना, आज बुधवार को दिन है। हमारा तो अहो भाग्य कि हमारे यहाँ मिलने को अवसर मिलियो ने, हमारे मनोरमा जी ने यहाँ पे बुलायो है, तो अपना कितना अच्छा भाग्य खुलिया भाई ने। आप भी यहाँ आओगा नहीं, दर्शन करोगा नहीं, तो वही प्रतिमा इतनी सकारात्मक है। तो सोलंकी परिवार का यहाँ इनकी बहू के नहीं सपना में आता था गणेश जी क्योंकि हमारे यहाँ से निकालो, हमारे यहाँ से निकालो। भाई उनको तो समझ नहीं पड़ती थी कि कहीं की एरिया में, तो उनने फिर परिवार में बताया हो कि देखो तो हमारे सपना में आए गणेश जी। तो फिर इनको पुरातन घर है वहाँ सनावद में, तो वहाँ जाके ने आंकड़ा का गणेश जी निकालिया पेड़ का नीचे से ने उनके यहाँ विराजमान करियो है। ने वही यहाँ की मानता भी है कि इनसे कहीं भी मांगो नहीं तो फटाफट पूरा हो जाए, ने वापस अपने बुला के रहे गणेश जी। और अपन यहाँ तक आया हाँ तो अथर्वशीर्ष को पाठ तो करांगे ही सही है कि नहीं। तो अगर कहीं गलती हुई जाए तो हमारे क्षमा कर दीजिए। आप सबका सामने अथर्वशीर्ष को पाठ करके बताऊँ मैं। ओम नमस्ते गणपतये, त्वमेव प्रत्यक्षं तत्त्वमसि, त्वमेव केवलं कर्तासि, त्वमेव केवलं धर्तासि, त्वमेव सर्वं खल्विदं ब्रह्मासि, त्वं साक्षादात्मासि नित्यं ऋतुं वच्मि सत्यं वच्मि, अवतं माम् अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानम् अवशिष्यम् अवपश्चातात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणार्थात् अवार्धरातात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वम् आनन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दादित्योऽसि तं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदितं तत्तो जायते सर्वं जगदितं तत्तस्तिष्ठति सर्वं जगदितं त्वयिलयमेष्यति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि तं गुणत्रयातीतः तं देहत्रयातीतः तं कालत्रयातीतः तं मूलाधारे स्थितियोऽसि नित्यं त्वं शक्तित्रात्मकः त्वां योगिनो ध्यायन्ति नित्यं तं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्वरों गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतः अर्धेन्दुलसितं तारेण हृदम् एतत्तव मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्तरूपं बिन्दुरुत्तरूपं नाथं सन्तानं संहिता संधि शेषा गणेश विद्या गणकऋषि निश्रदायति चंद्र गणपतिर्देवता ओम गं गणपते नमः। एकदंताय विद्महि वक्रतुंडाय धीमहि तन्नो दंतिं प्रचोदयात्। एकदंतं चतुरस्तं पाशमङ्कुधारिणं रदं च वरदं हस्ते बिभ्राणं मूषकध्वजं रक्तलम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पे सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वर। नमो व्रातपतये नमो गणपतये नमो प्रमथपतये नमस्ते तु लंबोदराय एकदंताय विघ्ननाशिने शिवसुताय श्री वरदमूर्तये नमो नमः। एतदर्थवशीर्षि योदिते स ब्रह्मभूयाय कल्पते स सर्वतः सुखमेधते स पंचमहापापात् प्रमुच्यते। सायं ध्यानो दिवसकृतं पापं नाशयति, रात्रध्यानो प्रातःकृतं पापं नाशयति, सायं प्रातो प्रयुञ्जानो अपापो भवति, सर्वत्राध्यानो अपविघ्नो भवति, धर्मार्थकाम मोक्षं च विदन्ति। इदम् अर्थं शिष्यं शिष्याय न देयं यो अधि महददास्यति स पापीयान् भवति। सहस्रावर्तनात् यं यं कामदीते तं तं नयन साधयेत्। अनेन गणपतिम् अभिषिञ्चन्ति चतुर्थ्यामश्नं जपति इत्यदर्थवर्णवाक्यं ब्रह्माद्यवर्णन विद्यातन विवेति कदाचनेति। यो दुर्वां कुरेर जयति स वैश्रवणोपमो भवति, यो लाजेर जयति स यशवान् भवति, स मेधावान् भवति, यो मोदक सहस्रेण यजति स वाञ्छित फलम् आप्नोति, यः साज्य समृद्धिदरे जयति स सर्वं लभते, स सर्वं लभते। अष्टौ ब्राह्मणान् सम्यक् ग्राहित्वा सूर्यवर्चस्वी भवति। सूर्यग्रहे महानद्यां प्रतिमा सन्निधौ वा धृत्वा सिद्धमन्त्रो भवति। महाविघ्नात् प्रमुच्यते, महादोषात् प्रमुच्यते, महापापात् प्रमुच्यते, ससर्विद् भवति, ससर्विद् भवति य एवं वेद इत्युपनिषत्। ओम शांति शांति शांति। जय गजानन।